अभिवादने अहमस्मै नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। साम्प्रतं प्रमुखाः वार्ताः। अद्य इतोपि चरमस्तरं भजेत राजनीतिपरः प्रचारः। पश्चिमबङ्गाले जनसभात्रयं समाचर्य सायं झारखण्डस्य सिंहभूमस्थले जनसभां सम्बोधयेत् प्रधानमन्त्री नरेन्द्र मोदी। तावत् अमित शाह कर्णाटक महाराष्ट्र गोवा राज्येषु प्रचाररतः स्यात्। जेपी नड्डा च गुजरात राज्ये कुर्यात् जनसभायोजनं मार्गीयं च प्रचारम्। विवर्धमाने तापमानमध्ये राजनीतिपरं तापमानाङ्कनमपि चरमस्तरं भजेते। राहुल गांधी ओडिशा राज्ये कोरापुट संसदीय क्षेत्रस्य रायगढ़ स्थले कुर्यात् प्रचारं। तावत् अखिलेश यादवः इटावा स्थले विधास्यते हुंकारम्। मायावती ममता तेजस्वी समेताः विपक्षिदलस्य नेतारः अपि समाचरन्तः सन्ति सवेगं प्रचारम्। अमेठी रायबरेली इति स्थलयोः कृते कांग्रेसदलस्य सन्देहावसानमद्य। मे मासिके 20 दिनाङ्के पञ्चमचरणाय लोकसभायाः अथ ओडिशा विधानसभा निर्वाचनार्थं नामाङ्कनस्य अन्तिमं दिनम्। अनेकेषां दलानां प्रत्याशिनः करिष्यन्ति आवेदनम्। मदिरा नीतिगत भ्रष्टाचार प्रकरणे आरोपिणः दिल्ल्याः मुख्यमन्त्रिणः अरविन्द केजरीवालस्य याचिकाम् आलक्ष्य अद्य उच्चतमन्यायालयः समाचरेत् वादश्रवणं। तावत् उच्च न्यायालये मनीष सिसोदिया इत्येतस्य कारागृहात् मुक्तिप्रकरणे अपि भवेत् वादश्रवणम्। केरलराज्ये प्रचण्डोष्णकारणेन आगामि 3 दिनानि यावत् विद्यालयाः महाविद्यालयाः पिनद्धाः। तेलंगाना ओडिशा पश्चिमबंगाल बिहार इत्येतेषां राज्यानाम् अनेकेषु स्थलेषु अपि निदाघलहरी प्रकोपः। दिनद्वयानन्तरं कथञ्चित् उपशमनस्य सम्भावना प्रकटितं गता। अपि च क्रीडावार्तायां वानखेड़े क्रीडाङ्गणे अद्य मुम्बै इण्डियन्स् इत्येतत् दलस्य सामुख्यं कोलकाता नाइट राइडर्स इति दलेन समं भवेत्। तावत् गतदिने क्रीडिते रोमाञ्चके द्वन्द्वे सनराइजर्स हैदराबाद इति दलेन राजस्थान रॉयल्स इति वृन्दं धावनाङ्केन पराभूतम्। साम्प्रतं विस्तृतीकृताः वार्ताः। प्रधानमन्त्री अथ भाजपेति दलस्य वरिष्ठः नेता च नरेन्द्र मोदी अद्य पश्चिमबंगाल झारखण्ड राज्ययोः नैर्वाचनिक जनसभाः समाचरेत्। अत्र क्रमे प्रथमं प्रधानमन्त्री नरेन्द्र मोदी पश्चिमबंगालस्य वर्धमानस्थले कृष्णानगरे ततः च बोलपुरस्थले जनसभात्रयं सम्बोधयेत्। सहैव प्रधानमन्त्री झारखण्ड राज्यस्य सिंहभूमस्थलं सम्प्राप्य सायं प्रायः 5 वादने एकां निर्वाचनपरां जनसभाम् उद्बोधयेत्। प्रधानमंत्री जूनागढ़ क्षेत्रे आयोजितायां निर्वाचनसभायां कांग्रेस दलीयं द्विमुखत्वमालक्ष्य पुनरपि प्रबलतया वाचा तर्जितवान्। संविधानस्य विषये ये वदन्ति ते केवलं पाखण्डमात्रं प्रदर्शयन्ति इत्येवं न्यरूपयत् प्रधानमन्त्री। असौ अवदत् वास्तविकता तु एषा एव यत् देशे कांग्रेस शासनावधौ संविधानद्वयमनुपाल्यते स्म। परं राष्ट्रिय जनतान्त्रिक संयुतेः प्रशासनावधौ तावत् 70-300तमस्य अनुच्छेदस्य जम्मू कश्मीरतः अपसारणम् अस्माभिः सुनिश्चितम्। प्रधानमन्त्री अवदत् यत् शासनस्वार्थम् उद्दिश्य कांग्रेसदलं जाति धर्म वेशभूषाधारैः सह देशस्य विभाजनमात्रमिच्छति इत्येव प्रतिभाति। प्रधानमन्त्री नरेन्द्र मोदी गुजरातस्य सुरेन्द्रनगरे संसारे भारतस्य वर्धमानस्य गौरवस्य विषये चर्चां कृतवान्। आदौ सः तत्र अवदत् यत् अद्यत्वे भारते निवेशार्थं बृहत् समवायाः स्पर्धमानाः सन्ति। असौ अवदत् यत् भारतं साम्प्रतम् आत्मनिर्भरं जायमानम्। आतङ्कवादिप्रेषकाः अद्य जानन्ति यत् भारतं तु इदानीं गृहं प्रविश्य आततायिनां संहारं करोति इति। रामशिवयोः मध्ये विभाजनदृष्ट्यर्थमपि कांग्रेसदलीयं राष्ट्रियाध्यक्षं मल्लिकार्जुन खड़गे इत्येतमसौ भर्त्सितवान्।
पाकिस्तानदेशः कांग्रेस राजकुमारं प्रधानमन्त्रित्वम् अभ्यर्पयितुं व्यग्रः अस्ति इत्येवम् आक्षिप्तवान् गुजरातस्य आणन्दनगरे आयोजितायां निर्वाचनसभायां प्रधानमन्त्री नरेन्द्र मोदी। कांग्रेसदले सव्यङ्ग्यं प्रधानमन्त्री अकथयत् सूक्ष्मदर्शकसाहाय्येन अपि देशे कांग्रेसदलस्य अन्वेषणं कठिनं प्रतिभाति इति। केन्द्रीय गृहमन्त्री अमित शाह बरेली नगरे निर्वाचन सभा सम्बोधनक्रमे प्रत्यपादयत् यत् एतत् निर्वाचनं नरेन्द्र मोदिने अनारतं तृतीयवारं प्रधानमन्त्रित्वम् अभ्यर्पयितुम् अनुष्ठीयमानमस्ति इति। ये चुनाव नरेंद्र मोदी जी को तीसरी बार प्रधानमंत्री बनाने का चुनाव है। ये चुनाव हमारे देश के अर्थतंत्र को संसार का तीसरे नंबर का अर्थतंत्र बनाने का चुनाव है। ये चुनाव 3 करोड़ लखपति दीदी बनाने का चुनाव है और ये चुनाव आतंकवाद और नक्सलवाद को समाप्त करने का चुनाव है। लोकसभा निर्वाचनम् अधिकृत्य भाजपेति दलपक्षतः अनुक्रमं प्रचाराभियानं प्रवर्तमानमस्ति। केन्द्रीय गृहमन्त्री अथ भाजपेति दलस्य वरिष्ठः प्रचारकः अमित शाहः अद्य कर्णाटक, महाराष्ट्र, गोवा राज्यत्रये तावत् निर्वाचनप्रचारं समाचरेत्। अमित शाह अद्य सर्वादौ कर्णाटकराज्यस्य चिक्कोडी लोकसभाक्षेत्रे जनसभां सम्बोधयेत्। ततः परं सः महाराष्ट्रस्य सिन्धुदुर्ग, रत्नागिरी इत्यत्र ततः च साङ्गली इति लोकसभाक्षेत्रे निर्वाचनजनसभाः समायोजयेत्। महाराष्ट्रस्य अनन्तरम् अमित शाह उत्तरवर्ति गोवा लोकसभा संसदीयक्षेत्रे प्रचारं समाचर्य राष्ट्रियजनतान्त्रिकसंयुतेः प्रत्याशी समर्थने जनमतं निवेदयेत्। भारतीय जनता पार्टी इति दलस्य राष्ट्रीय अध्यक्षः जगत्प्रकाश नड्डाः अद्य गुजरातराज्ये निर्वाचनप्रचारं समाचरेत्। एतस्मिन् क्रमिके प्रचारे सर्वादौ जेपी नड्डाः दाहोदस्थले एकां जनसभां समाचर्य भाजपेति दलस्य प्रत्याशी समर्थने जनतायाः समर्थनं निवेदयेत्। ततः अनन्तरं जगत्प्रकाश नड्डाः अहमदाबादस्थले मतदातृभिः समं संवादकार्यक्रमे सम्मिलितः भवेत्। एतदतिरिच्य जेपी नड्डाः कच्छस्थलस्य गान्धिधामस्थलं प्राप्य गान्धी मार्केट् इति आपणात् झण्डा चौक इति स्थलं यावत् मार्गीयं प्रचारमपि कुर्यात्। दिनावसाने तावत् भाजपेति दलाध्यक्षः गान्धिधामस्थले एव मतदातृभिः समं संवादमपि समाचरेत्। लोकसभा निर्वाचनप्रचारे सकलानि अपि दलानि सवेगं संलग्नानि सन्ति। विपक्षिदलानां वरिष्ठप्रचारकाः मतदातॄन् आक्रष्टुं सर्वात्मना प्रयतन्ते। तावत् बहुजन समाज पार्टी इति दलस्य अध्यक्षा मायावती इत्येषा उत्तरप्रदेशे प्रचारं समाचरति। तत्रैव विपक्षिसंयुत्याः प्रमुखं समाजवादी पार्टी इति दलमपि मतदातॄन् स्वदलपक्षे मतदानार्थं प्रचारं करोति। अत्रैव क्रमे समाजवादी पार्टी इति दलस्य अध्यक्षः अखिलेश यादवः उत्तरप्रदेशे अनुक्रमं प्रचारं समाचरति। तत्रैव बिहारराज्ये राष्ट्रीय जनतादलस्य नेता तेजस्वी यादवः अपि प्रचारे संलग्नः अस्ति। भारतीय जनता पार्टी इति दलेन महाराष्ट्रस्य पालघर लोकसभासने डॉक्टर हेमंत विष्णु सावरा इत्येषः प्रत्याशित्वेन उद्घोषितः अस्ति। एतेन सममेव महाराष्ट्रस्य सर्वेषु 48 आसनेषु महासंयुत्याः प्रत्याशिनां नामघोषणा सम्पूर्णतां गता। बहुजन समाज पार्टी इति दलेन लोकसभा निर्वाचनाय स्वीय प्रत्याशिनां 12 सूचिः प्रकाशिता अस्ति। अत्र 5 लोकसभा प्रत्याशिनां नामानि स्थापितानि सन्ति। एतदतिरिच्य उत्तरप्रदेशस्य एकस्मै आसनाय अथ विधानसभोपनिर्वाचनाय अपि प्रत्याशिनां नामानि घोषितानि सन्ति। कांग्रेसदलीयः महासचिवः जयराम रमेशः वार्ताहरसम्मेलने उक्तवान् यत् यदि कांग्रेसदलम् एतस्मिन् निर्वाचने शासनादेशं प्राप्नोति तर्हि आरक्षणस्य प्रतिशतता 50% यावत् प्रवर्धिता स्यात् इति।
राष्ट्रीय जनतादलस्य नेता तेजस्वी यादवः निरन्तरं स्वदलीये प्रचारकार्ये निमग्नः। तेन महासंयुतेः विजयस्य प्राबल्यं प्रकटय्य निरूपितं यत् एतस्मिन् क्रमे बिहारस्य जनता भाजपा इत्येतस्मै दलाय सम्यक् उत्तरं प्रदद्यात् इति। जम्मू कश्मीर नेशनल कॉन्फ्रेंस इत्येतस्य दलस्य नेता उमर अब्दुल्ला इत्यसौ बारामूला लोकसभासनात् स्वनामाङ्कनं प्रपूरितवान्। उमर अब्दुल्ला इत्यसौ तावत् 20 वर्षेभ्यः पश्चात् पुनः लोकसभानिर्वाचनसङ्गरे आगतः अस्ति इति अवधेयास्पदं तथ्यम्। देशे निर्वाचनप्रचारः चरमस्तरं स्पृशति। एतादृशे समये विपक्षिदलानि अपि देशे सर्वत्र प्रबलतया प्रचारकार्ये व्यस्तानि सन्ति। एतस्यां सरण्यां बसपा इत्येतस्य दलस्य प्रमुखा मायावती अपि ह्यः उत्तरप्रदेशस्य मैनपुरी नगरे प्रबले प्रचारे व्यस्ता आलक्षिता। मदिरा नीतिगत भ्रष्टाचार प्रकरणे दिल्ल्याः मुख्यमन्त्रिणः अरविन्द केजरीवालस्य याचिकाम् आलक्ष्य अद्य उच्चतमन्यायालयः वादश्रवणं समाचरेत्। ध्येयास्पदम् एतत् यत् मदिरा नीतिगत भ्रष्टाचार प्रकरणे स्वीयं निगडनम् आलक्ष्य अरविन्द केजरीवालः समाह्वानपरां याचिकां प्रस्तुतवान् आसीत्। अत्र प्रकरणे गते वादश्रवणावधौ शीर्षन्यायालयेन प्रवर्तननिदेशालयः अनेकान् प्रश्नान् पृष्टवान् आसीत्। IPL इति क्रिकेट प्रतियोगितायाम् अद्य मुम्बै इंडियन्स् इत्येतस्य दलस्य सामुख्यं कोलकाता नाइट राइडर्स इत्येतेन दलेन समं वानखेडे क्रीडाङ्गणे भवेत्। तावत् प्रतियोगितायां गतदिने क्रीडिते रोमाञ्चके द्वन्द्वे सनराइजर्स हैदराबाद इति दलेन राजस्थान रॉयल्स इति वृन्दम् 1 धावनाङ्केन पराभूतम्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।